ஐயா ராஜசூய யாகத்துக்கு உள்ள மந்திரங்கள், வாஜபேய யாக மந்திரங்கள், இப்படி நித்தியம் பாராயணம் பண்ணக்கூடிய மந்திரங்கள் எல்லாமே யாகத்துக்கு உள்ள மந்திரங்கள். கலியுகத்தில் இந்த யாகத்தெல்லாம் பண்ணுறது அவ்வளோ சுலபம் இல்லை. ஆனால் யாகத்துக்கு உள்ள மந்திரங்களை பாராயணமாக பகவத் சந்நிதியில் வந்து இப்படி பாராயணம் பண்ணினாலே அதோட பலன் நமக்கு லோகம் முழுக்க க்ஷேமத்தை கொடுக்கும். வேதோகிலோ தர்ம மூலம், வேதத்தின் மூலமாக தான் லோகத்துக்கு க்ஷேமத்தை கொடுக்க முடியும் அப்படின்னு மகரிஷிகள் நமக்கு கண்டுபிடிச்சி அவ தபசக்தினால நமக்கு இந்த மந்திரங்கள் எல்லாத்தையும் கொடுத்துருக்கா. ராமநவமி வரப்போகிறது, வசந்த நவராத்திரி இப்போ நடந்துட்டுருக்கு ஆரம்பிச்சு. ராமச்சந்திர பிரபு ஒரு தடவை ரெண்டு தடவை இல்லை, பல தடவை வாஜபேய யாகங்கள் நிறைய யாகங்களை அனுஷ்டானம் பண்ணி தான் அவரோட ராமராஜ்யத்தில் தேசம் முழுக்க யாருக்கும் எந்த பிரஜைகளுக்கும் எந்த ஒரு சிரமமும் இல்லாமல் ராஜ்ய பரிபாலனம் பண்ணினார். இப்போ நமக்கு கிடைச்ச இருக்கக்கூடிய ராஜாவா இருக்கக்கூடிய தேசத்தில் இருக்கக்கூடியவா அவாளும் பக்தி மார்க்கத்தில் இருந்துண்டு யதா ராஜா ததா பிரஜா அப்படின்னு சொல்லப்பட்ட பிரகாரம் அப்படி இருக்கிறதுனாலயே இந்த தேவஸ்தானத்தில் நிறைய தர்ம காரியங்கள் நடக்கிறது. மந்திரத்தோட அர்த்தத்தை எல்லாம் பார்த்தா நம்ம எப்படி பிரார்த்தனை பண்ணணும் பகவான் கிட்ட? தேஹி மே ததாமி தே நிமே தேஹி நிதே ததே நிஹாரமின்னிமே ஹரா நிஹாரன் நிஹராமி தே. உனக்கு வேண்டிய ஹவிர்பாகத்தை நான் கொடுக்குறேன், நீ அதை எடுத்துண்டு எனக்கு அனுகிரகம் பண்ணணும். அதோட அனுகிரகம் பண்ணிட்டு உன் காரியம் ஆயிடுத்து அப்படின்னு என்ன நீ மறந்துடக்கூடாது. உன் சமீபத்திலேயே என்னை வச்சுக்கணும். உன் சமீபத்திலேயே நான் இருந்தாதான் எனக்கு தர்மத்திலையும் பக்தியிலையும் என் மனசு இருக்கும். அதனால எப்பொழுதும் உன் சமீபத்திலேயே வச்சுக்கோ. அனுகிரகம் பண்ணியாச்சு போயிட்டு வான்னு அனுப்பிடாத என்ன அப்படின்னு இந்த மந்திரம் பிரார்த்தனை. பெருமாள் தரிசனத்துக்கு இத்தனை ஜனங்கள் வரும், ஒரு நிமிஷம் அரை நிமிஷம் தரிசனம் கிடைச்சிருது அப்படின்னாலும் திருப்பியும் எப்போ நமக்கு இந்த தரிசனம் கிடைக்கும் அப்படிங்கிற எண்ணத்திலேயே தான் ஒரு ஒரு பக்தாலும் திருப்பியும் போறா. புனர் தரிசனம் எப்போ நமக்கு கிடைக்கும், அது திருப்பியும் கிடைக்கணும் அப்படின்ற பிரார்த்தனையோட இன்னைக்கு அதே மாதிரி மகாமிருத்யுஞ்சய மந்திரமும் இன்னைக்கு பாராயணத்தில் வரப்போகிறது. யதா நஸ்ரேக சக்கரத் திரியம்பகம் யஜாமஹே சுகந்திம் புஷ்டிவர்தனம் உர்வாருகமிவ பந்தனான் மிருத்யோர்முக்ஷீயமாமிருதாத். ஒரு ஒரு ஜீவனுக்கும் இந்த மிருத்யுஞ்சய மந்திரம் ரொம்ப பிரசித்தமான மந்திரம். நிறைய பேருக்கு வியாதிலாம் வந்தால் இந்த மந்திரத்தை ஜபம் பண்ணினாலே எல்லா வியாதியும் போயிடும், மிருத்யு பயம் இருக்காது. எல்லாரும் பிரயாணங்கள்லாம் பண்ணுற சமயத்தில் அபமிருத்யு ஏற்படாமல் நல்லபடி எந்த ஆக்சிடெண்ட்டும் இல்லாமல் எல்லாருக்கும் இருக்கணுங்கிற பிரார்த்தனை. அது மட்டும் இல்லை, புஷ்டி வர்த்தனம் அப்படின்னா சரீரம் நல்லா புஷ்டியாக இருக்கணும், நிறைய ஐஸ்வர்யம் இருக்கணும் அப்படின்னு அர்த்தம். சரீர தனாதி விஷயாம் வர்த்தயதீதி புஷ்டிவர்தனா அப்படின்னு. நிறைய பணங்காசு இருக்குது ஆனால் ஆரோக்கியம் இல்லை அப்படின்னு இருக்கக்கூடாது. அதனால வேதம் பிரார்த்தனை பண்ணும்போதே ஒன்று பண்ணி ஒன்று பண்ணாமல் இருக்காது. இது ஆயுசு நிறைய இருக்கணும், வியாதி இல்லாமல் வாழ்நாள் முழுக்க இருக்கணும், ஐஸ்வர்யத்தை தானும் அனுபவித்து தர்ம காரியத்துக்கும் பண்ணணும் அப்படின்னு உயர்ந்த பிரார்த்தனை மந்திரங்கள் எல்லாமே இன்னைக்கு பாராயணம் பண்ண போகிறோம். எல்லா ஜனங்களும் ஸ்ரவணம் பண்ணி ஸ்ரேயஸை அடையணும் அப்படின்னு பிரார்த்தனை பண்ணி ஆரம்பிக்கிறோம். ஓம் ஸ்ரீ குருப்யோ நமஹ. ஹரி ஓம். சோமாய பித்ருமதே பித்ருமதே புரோடாசம் பித்ருமத இதி பித்ருமதே புரோடாசகம் ஷட்கபாலம் ஷட்கபாலன்னிஹ षट्कपालमिति षट् कपालम् निर्वपति वपति पितृभ्यः। पितृभ्यो बर्हिषद्भ्यः पितृभ्य इति पितृभ्यः बर्हिषद्भ्यो धानाः बर्हिषद्भ्य इति बर्हिषद्भ्यः धानाः पितृभ्यः पितृभ्योऽग्निष्वात्तेभ्यः पितृभ्य इति पितृभ्यः अग्निष्वात्तेभ्योऽभिवान्यायै अग्निष्वात्तेभ्य इत्यग्निस्वात्तेभ्यः अभिवान्यायै दुग्धे अभिवान्याया इत्यभिवान्यायै दुग्धे मंसम् मंसमेतत् एतत्ते ते तत तत ये च त्वाम् त्वामनो अन्वेतत् एतत्ते ते पितामह पितामह प्रपितामह प्रपितामहये प्रपितामहेति प्रपितामह ये च त्वाम् त्वामनो अन्वत्र अत्र पितरः पितरो यथा भागम् मन्दध्वम् यथा भागमिति यथा भागम् मन्दध्वगुं सुसन्दृशम् सुसन्दृशं त्वा सुसन्दृशमिति सुसन्दृशम् त्वा वयम् मघवन् मन्दिषीमहि मघवन्निति मघवन् मन्दिषीमहीति मन्दिषीमहि प्रणोणम् नोणम् पूर्णवन्धुरः पूर्णवन्धुरस्तुतः पूर्णवन्धुर इति पूर्णवन्धुरः स्तुतो यासि यासि वशान् वशागुम् अनो अन्वित्यनो यो जानो न्विन्द्र इन्द्रते ते हरी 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 अक्षन्नमीमदन्त अमीमदन्त हि ह्यव अवप्रियाः प्रिया अधूषत अधूषतेत्यधूषत अस्तोषत स्वभानवः स्वभानवो विप्राः स्वभानव इति स्वभानवः विप्राणविष्ठया नविष्ठया मती मतीति मती यो जानो न्विन्द्र इन्द्रते ते हरी हरी इति हरी अक्षन् पितरः पितरो मीमदन्त अमीमदन्त पितरः पितरोऽतीतृपन्त अतीतृपन्त पितरः पितरो मीमृजन्त अमीमृजन्त पितरः पितर इति पितरः परेत इत पितरः पितरः सोम्याः सोम्या गम्भीरैः गम्भीरैः पथिभिः पथिभिः पूर्व्यैः पथिभिरिति पथिभिः पूर्व्यैरिति पूर्व्यैः अथा पितॄन् पितॄन् सुविदत्रान् सुविदत्रागुम् अपि सुविदत्रानिति सुविदत्रान् अपीत इत यमेन यमेन ये सथमादम् मदन्ति सथमादमिति सथमादम् मदन्तीति मदन्ति मनो नो न्वा आहुवामहे हुवामहे नाराशकुंसेन नाराशकुंसेन स्तोमेन स्तोमेन पितॄणाम् च मन्मभिः मन्मभिरिति मन्मभिः आनः न एतु मनः। मनः पुनः पुनः क्रत्वे क्रत्वे दक्षाय दक्षाय जीवसे जीवस इति जीवसे ज्योक् च सूर्यम् सूर्यम् दृशे दृश इति दृशे पुनर्नः नः पितरः पितरो मनः मनो ददातु ददातु दैव्यः दैव्यो जनः जन इति जनः जीवं व्रातम् व्रातगुं सचेमहि सचेमहीति सचेमहि यदन्तरिक्षम् अन्तरिक्षं पृथिवीम् पृथिवीमुत उत द्यां द्यां यत् यन्मातरम् मातरं पितरम् पितरं वा जहिगुंसिमा जहिगुंसिमेति जहिगुंसिमा अग्निर्मा मा तस्मात् तस्मादेन सह येन सो गार्हपत्यः गार्हपत्यः गार्हपत्य इति गार्हपत्यः प्रमुञ्चतु मुञ्चतु दुरिता दुरिता यानि दुरितेति दुहो इता यानि चकृम चकृम करोतु करोतु माम् मामनेन सम् अनेन समित्यनेन सम् प्रतिपूरुषमेककपालान् प्रतिपूरुषमिति प्रतिपूरुषम् एककपालान्निः एककपालानित्येककपालान् निर्वपति वपत्येकम् एकमतिरिक्तम् अतिरिक्तं यावन्तः अतिरिक्तमित्यतिरिक्तम् यावन्तो गृह्याः गृह्याः स्मः स्मस्तेभ्यः तेभ्यः कम् कमकरम् अकरम् पशूनाम् पशूनागुं शर्म शर्मासि असि शर्म शर्म यजमानस्य यजमानस्य शर्म शर्म मे मे यच्छ यच्छैकः एक एव एव रुद्रः रुद्रो न द्वितीयाय द्वितीयाय तस्थे तस्थ आघुः आघुस्ते ते रुद्र रुद्र पशुः पशुस्तं तं जुषस्व जुषस्वैषः एष ते ते रुद्र रुद्रभागः भागः सह सह स्वस्राः स्वस्राम्बिकया अम्बिकया तं तं जुषस्व जुषस्व भेषजम् भेषजं गवे गवेश्वाय अश्वाय पुरुषाय पुरुषाय भेषजम् भेषजमथो अथो अस्मभ्यम् अथो इत्यथो अस्मभ्यम् भेषजम् अस्मभ्यमित्यस्माभ्यम् भेषजगुं सुभेषजम् सुभेषजं यथा सुभेषजमिति सुभेषजम् यथा सति असतीत्यसति सुगं मेषाय सुगमिति सुगं मेषाय मेष्यै मेष्या अवाम्ब अम्ब रुद्रम् रुद्रमधिमहि अधिमह्यव अवदेवम् देवं त्र्यम्बकम् त्र्यम्बकमिति त्र्यम्बकम् यथा नः न श्रेयसः। श्रेयसः करत् करद्यथा यथा नः नो वस्यसः करत् करद्यथा यथा नः पशुमतः करत् पशुमत इति पशुमतः करद्यथा यथा नः नो व्यवसाययात् व्यवसाययादिति अवसाययात् त्र्यम्बकं यजामहे त्र्यम्बकमिति त्र्यम्बकम् यजामहे सुगन्धिं पुष्टिवर्धनम् सुगन्धिमिति सुगन्धिम् पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिव इव बन्धनान् मृत्योर्मुक्षीय मामृतात् अमृतादित्यमृतात् एष ते रुद्रभागः भागस्थं जुषस्व तेन अवसेन परो मूजवतोति मूजवत इति मूजवतः अतीः ह्यवततधन्वा अवततधन्वा पिनाकहस्तः अवततधन्वेत्यवतत धन्वा पिनाकहस्तः कृत्तिवासाः पिनाकहस्त इति पिनाकहस्तः कृत्तिवासा इति कृत्तिवासाः ऐन्द्राग्नं द्वादशकपालम् ऐन्द्राग्नमित्यैन्द्र अग्नम् द्वादशकपालम् वैश्वदेवम् द्वादशकपालमिति द्वादशकपालम् वैश्वदेवम् चरुम् वैश्वदेवमिति वैश्वदेवम् चरुमिन्द्राय इन्द्राय शुनासीराय पुरोडाशम् द्वादशकपालम् वायव्यम् द्वादशकपालमिति द्वादशकपालम् वायव्यम् पयः सौर्यम् सौर्यमेककपालम् एककपालम् द्वादशकवम् एककपालमित्येककपालम् द्वादशकवगुं सीरम् द्वादशकवमिति द्वादशकवम् सीरम् दक्षिणाग्नेयम् आग्नेयमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपति वपति रौद्रम् गावीधुकम् चरुमैन्द्रम् ऐन्द्रम् दधि वारुणम् वारुणं यवमयम् चरुम् यवमयमिति यवमयम् चरुम् वहिनी धेनुः धेनुर्दक्षिणा ये देवाः पुरःसदः पुरःसदोऽग्निनेत्राः पुरःसद इति पुरः सदः अग्निनेत्रा दक्षिणसदः अग्निनेत्रा इत्यग्निनेत्राः दक्षिणसदो यमनेत्राः दक्षिणसद इति दक्षिणसदः यमनेत्राः पश्चात्सदः यमनेत्रा इति यमनेत्राः। पश्चात्सदः सवितृनेत्राः पश्चात्सद इति पश्चात् सदः सवितृनेत्रा उत्तरसदः सवितृनेत्रा इति सवितृनेत्राः उत्तरसदो वरुणनेत्राः उत्तरसद इत्युत्तर सदः वरुणनेत्रा उपरिषदः वरुणनेत्रा इति वरुणनेत्राः उपरिषदो बृहस्पतिनेत्राः उपरिषद इत्युपरि सदः बृहस्पतिनेत्रा रक्षोहणः बृहस्पतिनेत्रा इति बृहस्पतिनेत्राः रक्षोहणस्ते रक्षोहण इति रक्षः हणः तेनः नः पान्तु पान्तु ते तेनः नो वन्तु अवन्तु तेभ्यः तेभ्यो नमः नमस्तेभ्यः तेभ्यः स्वाहा स्वाहा समूढम् समूढगो रक्षः समूढमिति सम्ऊढम् रक्षः सन्दग्धम् सन्दग्धगो रक्षः सन्दग्धमिति सन्दग्धम् रक्ष इदम् इदमहम् अहगो रक्षः रक्षोभि अभिसं सन्दहामि दहाम्यग्नये अग्नये रक्षोऽग्ने रक्षोऽग्ने स्वाहा रक्षोऽघ्न इति रक्षः अग्ने स्वाहा यमाय यमाय सवित्रे सवित्रे वरुणाय वरुणाय बृहस्पतये बृहस्पतये दुवस्वते दुवस्वते रक्षोघ्ने रक्षोघ्ने स्वाहा रक्षोघ्न इति रक्षः घ्ने स्वाहा प्रष्टिवाही प्रष्टिवाही रथः प्रष्टिवाहीति प्रष्टिवाही रथो दक्षिणा दक्षिणा देवस्य देवस्य सवा त्वा सवितुः सवितुः प्रसवे प्रसवे अश्विनोः प्रसव इति प्रसवे अश्विनोर्बाहुभ्याम् बाहुभ्याम् पूष्णः बाहुभ्यामिति बाहुभ्याम् पूष्णो हस्ताभ्याम् हस्ताभ्यागुं रक्षसः रक्षसो वधम् वधम् जुहोमि जुहोमि हतम् हतगुं रक्षः रक्षो वधिष्म अवधिष्म रक्षः रक्षो यत् यद्वस्ते वस्ते तत् तद्दक्षिणा दक्षिणेति दक्षिणा धात्रे पुरोडाशम् पुरोडाशम् द्वादशकपालम् द्वादशकपालम् निः द्वादशकपालमिति द्वादशकपालम् निर्वपति वपत्यनुमत्यै अनुमत्यै चरम् अनुमत्या इत्यनुमत्यै चरगुं राकायै राकायै चरुम् चरगुं शनिवाल्यै शनिवाल्यै चरुम् चरम् गुह्वै गुह्वै चरुम् चरुम् मिथुनौ मिथुनौ गावौ गावौ दक्षिणा दक्षिणाग्नावैष्णवम् आज्ञावैष्णवमेकादशकपालम् आज्ञावैष्णवमित्याज्ञावैष्णवम् एकादशकपालम् निः एकादशकपालमित्येकादशकपालम् निर्वपति वपत्यैन्द्रावैष्णवम् ऐन्द्रावैष्णवमेकादशकपालम् ऐन्द्रावैष्णवमित्यैन्द्रावैष्णवम्। एकादशकपालम् वैष्णवम् एकादशकपालमित्येकादशकपालम् वैष्णवम् त्रिकपालम् त्रिकपालम् वामनः त्रिकपालमिति त्रिकपालम् वामनो वहि वहि दक्षिणा दक्षिणाग्निशोमीयम् अग्निशोमीयमेकादशकपालम् अग्निशोमीयमित्यग्निसोमीयम् एकादशकपालगुमिः एकादशकपालमित्येकादशकपालम् निर्वपति वपतीन्द्रासोमीयम् इन्द्रासोमीयमेकादशकपालम् इन्द्रासोमीयमितीन्द्रासोमीयम् एकादशकपालकौ सौम्यम् एकादशकपालमित्येकादशकपालम् सौम्यम् चरम् चरम् बभ्रुः बभ्रुर्दक्षिणा दक्षिणा सोमापौष्णम् सोमापौष्णम् चरम् सोमापौष्णमिति सोमापौष्णम् चरन्निः निर्वपति वपत्यैन्द्रापौष्णम् ऐन्द्रापौष्णम् चरम् ऐन्द्रापौष्णमित्यैन्द्रापौष्णम् चरम् पौष्णम् पौष्णम् चरम् चरम् श्यामो दक्षिणा दक्षिणा वैश्वानरम् वैश्वानरम् द्वादशकपालम् द्वादशकपालन्निः द्वादशकपालमिति द्वादशकपालम् निर्वपति पवति हिरण्यम् हिरण्यम् दक्षिणा दक्षिणा वारुणम् वारुणम् यवमयम् यवमयम् चरुम् यवमयमिति यवमयम् चरुमश्वः अश्वो दक्षिणा दक्षिणेति दक्षिणा बार्हस्पत्यम् चरम् चरन्निः निर्वपति वपति ब्रह्मणः ब्रह्मणो गृहे गृहे शितिपृष्ठः शितिपृष्ठो दक्षिणा शितिपृष्ठ इति शितिपृष्ठः दक्षिणैन्द्रम् ऐन्द्रमेकादशकपालम् एकादशकपालकौ राजन्यस्य एकादशकपालमित्येकादशकपालम् राजन्यस्य गृहे गृहऋषभः ऋषभो दक्षिणा दक्षिणादित्यम् आदित्यम् चरम् चरम् महिष्यै महिष्यै गृहे गृहे धेनुः धेनुर्दक्षिणा दक्षिणा नैरृतम् नैरृतम् चरम् नैरृतमिति नैरृतम् चरम् परिवृत्यै परिवृत्यै गृहे परिवृत्या इति परिवृत्यै गृहे कृष्णानाम् कृष्णानाम् व्रीहीणाम् व्रीहीणाम् नखनिर्भिन्नम् नखनिर्भिन्नम् कृष्णा नखनिर्भिन्नमिति नखनिर्भिन्नम् कृष्णा कूटा कूटा दक्षिणा दक्षिणाग्नेयम् आग्नेयमष्टाकपालम् अष्टाकपालकौ सेनान्यः अष्टाकपालमित्यष्टाकपालम् सेनान्यो गृहे सेनान्य इति सेनान्यः गृहे हिरण्यम् हिरण्यम् दक्षिणा दक्षिणा वारुणम् वारुणम् दशकपालम् दशकपालकौ सोतस्य दशकपालमिति दशकपालम् सोतस्य गृहे गृहे महानिरष्टः महानिरष्टो दक्षिणा महानिरष्ट इति महानिरष्टः दक्षिणा मारुतम् मारुतकौ सप्तकपालम् सप्तकपालम् ग्रामण्यः सप्तकपालमिति सप्तकपालम् ग्रामण्यो गृहे ग्रामण्य इति ग्रामण्यः। गृहे पृश्निः पृश्निर्दक्षिणा दक्षिणा सावित्रम् सावित्रम् द्वादशकपालम् द्वादशकपालम् क्षत्तुः द्वादशकपालमिति द्वादशकपालम् क्षत्तुर्गृहे गृह उपध्वस्तः उपध्वस्तो दक्षिणा उपध्वस्त इत्युपध्वस्तः दक्षिणाश्विनम् आश्विनम् द्विकपालम् द्विकपालकौ सङ्ग्रहेतुः द्विकपालमिति द्विकपालम् सङ्ग्रहेतुर्गृहे सङ्ग्रहेतुरिति सङ्ग्रहेतुः गृहे सवात्यौ दक्षिणा सवात्याविति सवात्यौ दक्षिणा पौष्णम् पौष्णम् चरुम् चरुम् भागदुघस्य गृहे भागदुघस्येति भागदुघस्य गृहे श्यामः श्यामो दक्षिणा दक्षिणा रौद्रम् रौद्रम् गावेधुकम् गावेधुकम् चरुम् चरुमक्षावापस्य अक्षावापस्य गृहे अक्षावापस्येत्यक्ष आवापस्य गृहे शबलः शबल उद्वारः उद्वारो दक्षिणा उद्वार इत्युद्वारः दक्षिणेन्द्राय इन्द्राय सुत्राम्ने पुरोडाशम् सुत्राम्न इति सोत्राम्ने पुरोडाशमेकादशकपालम् एकादशकपालम् प्रति एकादशकपालमित्येकादशकपालम् प्रतिनिः निर्वपति वपतीन्द्राय इन्द्रायागुं होमुचे अगुं होमुचेयम् अगुं होमुच इत्यगुं मुचे अयन्नः नो राजा राजा वृत्रः वृत्रः राजा वृत्रहेति वृत्रः राजा भूत्वा भूत्वा वृत्रम् वृत्रम् मध्यात् मध्यान्मैत्राबार्हस्पत्यम् मैत्राबार्हस्पत्यम् भवति मैत्राबार्हस्पत्यमिति मैत्राबार्हस्पत्यम् भवति श्वेतायै श्वेतायै श्वेतवत्सायै श्वेतवत्सायै दुग्धे श्वेतवत्साया इति श्वेतवत्सायै दुग्धे स्वयं मूर्ते स्वयं मसिते स्वयं मूर्त इति स्वयं मूर्ते स्वयं मथिताज्ये स्वयं मथित इति स्वयं मथिते आज्याश्वत्थे आश्वत्थे पात्रे पात्रे चतुस्रक्तौ चतुस्रक्तौ स्वयमवपन्नायै चतुस्रक्ताविति चतुः स्रक्तौ स्वयमवपन्नायै शाखायै स्वयमवपन्नाया इति स्वयम् अवपन्नायै शाखायै कर्णान् कर्णागिश्च चाकर्णान् अकर्णागिश्च च तण्डुलान् तण्डुलान् विचिनुयात् चिनुयाद्ये ये कर्णाः कर्णाः सः स पयसि पयसि बार्हस्पत्यः बार्हस्पत्यो ये कर्णाः अकर्णाः सः साज्ये आज्ये मैत्रः मैत्रः स्वयं कृता वेदिः स्वयं कृतेति स्वयं कृता वेदिर्भवति भवति स्वयं दिनं बर्हिः स्वयं दिनमिति स्वयं दिनं बर्हिः स्वयं कृत इत्मः स्वयं कृत इति स्वयं कृतः इत्मः सा सैव एव श्वेता श्वेता श्वेतवत्सा। दक्षिणा श्वेतवत्सेति श्वेतवत्सा दक्षिणेति दक्षिणा अग्नये गृहपतये गृहपतये पुरोडाशम् गृहपतय इति गृहपतये पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपति वपति कृष्णानाम् कृष्णानाम् व्रीहीणाम् व्रीहीणागौ सोमाय सोमाय वनस्पतये वनस्पतये श्यामाकम् श्यामाकम् चरम् चरगो सवित्रे सवित्रे सत्यप्रसवाय सत्यप्रसवाय पुरोडाशम् सत्यप्रसवायेति सत्यप्रसवाय पुरोडाशम् द्वादशकपालम् द्वादशकपालमाशूनाम् द्वादशकपालमिति द्वादशकपालम् आशूनाम् व्रीहीणाम् व्रीहीणागौ रुद्राय रुद्राय पशुपतये पशुपतये गावीधृतम् पशुपतय इति पशुपतये गावीधृतम् चरम् चरम् बृहस्पतये बृहस्पतये वाचः वाचस्पतये पतये नैवारम् नैवारम् चरम् चरुमिन्द्राय इन्द्राय ज्येष्ठाय ज्येष्ठाय पुरोडाशम् पुरोडाशमेकादशकपालम् एकादशकपालम् महाव्रीहीणा एकादशकपालमित्येकादशकपालम् महाव्रीहीणाम् मित्राय महाव्रीहीणामिति महाव्रीहीणाम् मित्राय सत्याय सत्यायाम्बानाम् आम्बानाम् चरम् चरम् वरुणाय वरुणाय धर्मपतये धर्मपतये यवमयम् धर्मपतय इति धर्मपतये यवमयम् चरम् यवमयमिति यवमयम् चरगो सविता सविता त्वा त्वा प्रसवानाम् प्रसवानागौ सुवता प्रसवानामिति प्रसवानाम् सुवतामग्निः अग्निर्गृहपतीनाम् गृहपतीनागौ सोमः गृहपतीनामिति गृहपतीनाम् सोमो वनस्पतीनाम् वनस्पतीनागौ रुद्रः रुद्रः पशूनाम् पशूनाम् बृहस्पतिः बृहस्पतिर्वाचाम् वाचामिन्द्रः इन्द्रो ज्येष्ठानाम् ज्येष्ठानाम् मित्रः मित्रः सत्यानाम् सत्यानाम् वरुणः वरुणो धर्मपतीनाम् धर्मपतीनाम् ये धर्मपतीनामिति धर्मपतीनाम् ये देवाः देवा देवसुवः देवसुवस्था देवसुव इति देवसुवः स्थते त इमम् इममामुष्यायणम् आमुष्यायणमनमित्राय अनमित्राय सुवध्वम् सुवध्वम् महते महते क्षत्राय क्षत्राय महते महत आधिपत्याय आधिपत्याय महते आधिपत्यायेत्याधिपत्याय महते जानराज्याय जानराज्यायैषः जानराज्यायेति जानराज्याय एषवः वो भरताः भरता राजा राजा सोमः सोमोऽस्माकम् अस्माकम् ब्राह्मणानाम् ब्राह्मणानागुं राजा राजा प्रदित्यते यन्नाम नाम राज्यम् राज्यमधायि। अधायि स्वाम् स्वाम् तनुवम् वरुणः वरुणो अशिश्रेच्छुचेः शुचेर्मित्रस्य मित्रस्य व्रत्या अभूमामन्महि अमन्महि महतः महत ऋतस्य नाम सर्वे व्राता वरुणस्याभूवन् अभूवन् विमित्रः मित्र एवैररातिम् अरातिमतारीत् अतारीदशोषुदन्त यज्ञिया ऋतेन व्यो उत्त्रितः त्रितो जरिमाणम् नः आनड्विष्णोः क्रमोऽसि असि विष्णोः क्रान्तमसि असि विष्णोः विष्णोर्विक्रान्तम् विक्रान्तमसि विक्रान्तमिति विक्रान्तम् असीत्यसि। श्रियकान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरि हरि ओम्। गोविन्द।